రే కృష్ణాన్ని సృష్టి భేద వర్ణనము మూడవ రాగం వైకుంఠవర్దిత బ్రసాదత్ अम्भोजयेन रसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथा स्थिरच्छां जातिर्मनुष्यनिवहानपि देवभेदान् कृष्णां मिथ्याग्रहास्मिमतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविदां ससृष्ट्वा उद्दामतामसपदार्थविदानदूनः तेने त्वदीयचरणं विशुद्धै कृष्णं तावत्स स सर्जमनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीं कृष्णा तावत् प्रकोपमुदितं प्रतिरिन्दतोऽस्य ब्रूमद्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेति आदौ रुरोद किल तेन स रुद्रनामा कृष्णा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिता च दुर्दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः विरचनाय च सादरं तं कृष्णा रुद्राभिसृष्टभयदाकृति रुद्रसङ्घा सम्पूर्यमाणभुवनत्रय भीतचेताः मा प्रजा सृजतपक्षरमङ्गलायेति आचष्टतं कमलभूर्भवदीरितात्मा कृष्णा तस्यात सर्गरसिकस्य मरीचरत्रिः तत्रागिरः क्रतुमुनिः पुनः पुलस्त्यः अङ्गादजायुत बृगच्च वसिष्ठदक्षौ श्रीनारद च भगवन् भवदङ्ग्रिदासः कृष्णा धर्मादिकानभिसृजन्नतकर्दमञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैस्सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् कृष्णा वेदान् पुराणानि सर्वविद्याः कुर्वन्नि जाननगणाचतुराननासौ पुत्रेषु तेषु विनिदाय स सर्गवृद्धिम् आप्राप्नुवं तव पदाम्बुजमाश्रितोऽभूत् कृष्णां जानन्नुपायमतदेहमजो विभ्यां श्रीपुंस भावमभजन्मनु तद्वदूभ्याम् కులాని వివర్ధయం స్వం గోవి మారుత రోగాన్ కృష్ణ సృష్టి వర్ణనము అని పదవదశకం సమాప్తం హరే కృష్ణ